अद्य उत्तम काव्यस्य प्रसंगः वर्तते। पंडितराज मते उत्तम काव्यं तदेव उच्यते यद मम्मटादिभिः मध्यम काव्यत्वेन स्वीकृतम् अस्ति। उत्तम काव्यस्य लक्षणम् इदं वर्तते यत्र व्यङ्ग्यम् अप्रधानमेव सत् चमत्कार कारणं तद्वितीयम्। तदिति पदेन काव्यं गृह्यते। तत्काव्यं द्वितीयम् अर्थात उत्तमम् उच्यते। यत्र यस्मिन् अप्रधानम् एव सत् व्यङ्ग्यं चमत्कार कारणं भवति। यस्मिन् काव्ये व्यङ्ग्यम् अप्रधानम् एव भवति किन्तु चमत्कार कारणं भवति, चमत्कारी भवति। तत्काव्यम् उत्तमम् उच्यते। अस्मिन् काव्ये व्यङ्ग्यम् अप्रधानं भवति। वाच्यापेक्षया व्यङ्ग्यम् अत्र अप्रधानं भवति किन्तु तदेव व्यङ्ग्यं चमत्कारस्य कारणं भवति, चमत्कारजनकं भवति। इत्थम् अप्रधान चमत्कारी व्यङ्ग्यकं काव्यम् उत्तमम् इति निष्कर्षः भवति। अत्र एवकारस्य प्रयोगः वर्तते। तो एवकारेण किंचित अत्र व्यवच्छेद्यम् अस्ति, निषेध्यम् अस्ति। यदि एवकारः अत्र न दीयते तर्हि अस्य लक्षणस्य अर्थः भवेत् यत्र चमत्कार कारणम् अप्रधानं व्यङ्ग्यं भवति तत्काव्यम् उत्तमम् उच्यते। एवकाराभावे यदा एवं अर्थः निष्पन्नः भवति तदा दोषः भवति। ध्वनि काव्ये उत्तमोत्तम काव्ये उत्तम काव्य लक्षणस्य अतिव्याप्तिः स्यात्। यथा पूर्वं प्रतिपादितं निःशेषच्युत चन्दनम् इति ध्वनेः उदाहरणम् अस्ति। इदं पद्यम् उत्तमोत्तम काव्यं वर्तते। अत्र वाच्यार्थः अस्ति तदन्तिक गमन
निषेध रूपः व्यंग्यार्थः वर्तते रमणाय गमनम रमण प्रयोजनक गमन विधि व्यंग्यार्थः अस्ति वस्तु रूपः। पुनश्च अन्ते वक्त्र्यां नायिकायां वियोग कालावच्छिन्ना रतिः प्रतीयते, अतः विप्रलम्भ श्रृंगारः रसः अन्ते व्यज्यते। एवं निशेषेति पद्ये निषेध रूपः अर्थः वाच्यः अस्ति, तदनन्तरं विधि रूपः अर्थः व्यंग्यः अस्ति, पुनश्च तेन विधि रूपेण अर्थेन रमणाय तदन्तिक गमन रूपेण अर्थेन विप्रलम्भ श्रृंगारः व्यज्यते उद्दीप्यते। यदा नायिका जानाति यदियं रमणाय मम नायकं प्रति गतवती तदा तस्य विरहः वर्धते। अत्र वाच्यापेक्षया रमणाय गमन रूपं यद् व्यंग्यम् अस्ति तत् प्रधानम् अस्ति। तस्मादपि व्यंग्यात् विप्रलम्भ श्रृंगारः तत्र प्रधानं वर्तते। एवं आन्तरालिकं यत् व्यंग्यं वर्तते, मध्ये यद् व्यंग्यम् अस्ति रमणाय तदन्तिक गमन रूपं व्यंग्यं यद् वर्तते तत् वाच्यापेक्षया प्रधानम् अस्ति, किन्तु विप्रलम्भ श्रृंगारं प्रति व्यंजकत्वेन तद् व्यंग्यम् अप्रधानं वर्तते। तो यत्र आन्तरालिकं व्यंग्यं वाच्यापेक्षया प्रधानं भवति, किन्तु व्यंग्यान्तरापेक्षया अप्रधानं भवति, तत्र ध्वनि काव्यं स्वीक्रियते, उत्तमोत्तम काव्यं स्वीक्रियते इति पूर्वं प्रतिपादितम्। यदि उत्तम काव्य लक्षणे केवलम उच्यते कि यत्र व्यंग्यम अप्रधानम भवति तद उत्तमं वर्तते, तदा तु निशेष इति पद्ये तदन्तिक गमन रूपे व्यंग्ये वाच्यापेक्षया प्राधान्यम आदाय एवं च रसापेक्षया अप्राधान्यम आदाय गुणीभूत व्यंग्यत्वं तत्र स्यात्। आंतरालिके व्यंग्ये पारयंतिक व्यंग्यापेक्षया अप्रधानत्वम् अस्ति, वाच्यापेक्षया तो प्राधान्यम् अस्ति, किन्तु पारयंतिकं यत् व्यंग्यम रसरूपं वर्तते तदपेक्षया आंतरालिके व्यंग्ये अप्रधानता अस्ति। यतो हि आंतरालिकं व्यंग्यम पारयंतिक व्यंग्यस्य रसस्य व्यंजकत्वेन उपकारकम् अस्ति,
व्यंग्यम प्रति अंगम वर्तते। यदि यत्र एव शब्दः न दीयते तदा ध्वनि काव्ये आंतरालिके व्यंग्ये रसादि रूपम व्यंग्यांतरम आदाय अप्राधान्यम तत्र भवति। अतः तेन अप्राधान्येन ध्वनि काव्येपि उत्तम काव्यस्य लक्षणस्य अतिव्याप्ति स्यात्। तो यत्र व्यंग्यम अप्रधानम एव सद्भवत् चमत्कार कारणम भवति तद्वितीयं वर्तते। अग्रे उच्यते वाच्यापेक्षया प्रधानीभूतम् व्यंग्यांतरम आदाय गुणीभूतं च व्यंग्यम आदाय अतिव्याप्ति वारणाय अवधारणम् अस्ति। एवकारेण अवधारणं क्रियते कि यत्र व्यंग्यम अप्रधानम एव भवेत् वाच्यापेक्षयापि तत्र अप्राधान्यम भवेत्। व्यंग्यांतरापेक्षया अप्राधान्यम यदि भवति तर्हि भवतु, किंतु वाच्यापेक्षया यत्र वाच्यः यः अर्थः द्वितीयः तदन्तिक गमन निषेध रूपः वाच्यः तस्य वाच्यस्य अपेक्षया प्रधानीभूतं व्यंग्यम प्रधानीभूतं यत् व्यंग्यम वर्तते रमणाय तदन्तिक गमन रूपम। पुनश्च व्यंग्यांतरम आदाय व्यंग्यांतरम अन्यद व्यंग्यम विप्रलंब श्रृंगारम तत्र आदाय गुणीभूतं यत् वर्तते व्यंग्यम रमणाय तदन्तिक गमन रूपम व्यंग्यम। तादृशं व्यंग्यं गृहीत्वा तादृशेन व्यंग्येन उत्तम काव्यस्य अतिव्याप्तिः न भवेत् उत्तमोत्तम काव्ये। अतः अतिव्याप्तेः वारणाय अवधारणं दत्तम्। एवकार निवेशस्य इदमेव प्रयोजनम् यद ध्वनि काव्ये उत्तमोत्तम काव्ये उत्तम काव्यस्य लक्षणं न गच्छेत्। अतएव अवधारणं दत्तम्। अत्र मर्म प्रकाशे उक्तं यत् अयं स रसनोत्कर्षी पीनस्तन विमर्दनः नाभ्योरुजघन स्पर्शी निविभिस्रंसनः करः। अत्र अपरांग नामकं गुणीभूत व्यंग्यम काव्यम अस्ति। उत्तमं काव्यम वर्तते। अयं श्लोकः महाभारते स्त्री पर्वणि वर्तते। युद्ध भूमौ स्वपत्युः भूरिश्रवसः छिन्नं हस्तम् आदाय तस्य पत्नी विलपति।
अयमेव छिन्नः यः हस्तः स पूर्वं मम रसनोत्कर्षी आसीत् पीनस्तन विमर्दनः आसीत्। और अयमेव हस्तः नाभिं ऊरुजुगलं जघनं च स्पृशति स्म एवं नीविं कटिवस्त्रबन्धनं स्रंसयति स्म शिथिलयति स्म। अत्र वाच्यार्थः वर्तते करकर्तृकं रसनोत्कर्षणादि। करेण रसनादीनां उत्कर्षणादि यत् वर्तते तदस्ति वाच्यार्थः। अनेन श्रृंगाररसः यत्र व्यज्यते रतिः व्यज्यते। किंतु रतेः आलम्बन विभावः यः वर्तते भूरिस्रवाः स मृतः। अतः रतेः आश्रयः नष्टः अस्ति। अतः एषा रतिः स्मर्यमाना वर्तते। भूरिश्रवसः पत्नी करकर्तृकं रसनोत्कर्षणादि अत्र स्मरति। रतेः आश्रयः विच्छिन्नः अतः रतिः प्रतीयते। सा रतिः पार्यन्तिकं करुणरसम् उद्दीपयति। अतः केचित् ब्रुवन्ति यत् वाच्यापेक्षया अत्र रतिः श्रृंगारः यः वर्तते स प्रधानम् अस्ति। किंतु तदपेक्षया यः वर्तते करुणरसः पार्यन्तिकः स करुणरसः अंगी अस्ति। तदपेक्षया श्रृंगारे अंगता वर्तते। अतः अत्रापि उत्तमोत्तम काव्यत्वम् एव अस्ति इति केषाञ्चित् मतम्। किंतु एवं न वक्तव्यम्। अयं स रसनोत्कर्षी इति पद्ये श्रृंगारापेक्षया श्रृंगारस्य व्यंजकं यत् रसनोत्कर्षणादि वर्तते तदेव स्मर्यमानं शोकम् उद्दीपयति शोकं वर्धयति। अतः अत्रापि श्रृंगाररसापेक्षया वाच्यस्यैव प्राधान्यम् अस्ति। अतः तत्र उत्तमकाव्यमेव भवति। उत्तमकाव्यत्वमेव तत्र स्वीकार्यम्। अतएव मर्म प्रकाशे लिखितम् अपरांगोदाहरणे अयं स रसनोत्कर्षी इत्यत्रापि वाच्यापेक्षया श्रृंगारस्य न प्राधान्यम् शोकोत्कर्षकतया
श्रृंगार रूप व्यंग्यापेक्षया वाच्यस्यैव चमत्कारित्वेन प्राधान्यम् अस्ति। गुणीभूत व्यंग्य प्रकरणे श्रृंगारादयः शब्दाः रत्यादि स्थायी भावपराः भवन्ति। वस्तुतः अखंडस्य श्रृंगारादि रूपस्य रसस्य अंगता क्वचित न संभवति इति आलंकारिकानां सिद्धान्तः वर्तते। अत्र बहुविचारितम् अस्ति रसचंद्रिकायां सरलायां। तत्र विशेष रूपेण अत्र न प्रविश्यते, मूलम् अनुश्रीयते। तर्हि एवं जातम् यस्मिन् काव्ये व्यंग्यार्थे अप्रधानता एव भवति। सर्वथा अप्रधानता भवति। वाच्यापेक्षयापि व्यंग्यान्तरापेक्षयापि सर्वथा यत्र व्यंग्यार्थे अप्रधानता भवति तत्र उत्तम काव्यत्वम्। तत्र यत्र व्यंग्यम् अप्रधानम् एव भवति तद्वितीयम्। त एवकारेण उत्तमोत्तम काव्यलक्षणे अस्य काव्यलक्षणस्य अतिव्याप्तिः निवार्यते। अतएव उच्यते तेन तस्य ध्वनित्वम् एव। एवकारः यत्र दत्तः तेन अवधारणेन तस्य ध्वनित्वम् एव अत्र इष्टम्। तस्य कस्य? तस्य काव्यस्य ध्वनित्वम् इष्टम्। तत्काव्यं ध्वनिरेव भवति, उत्तमोत्तमम् एव भवति यत्र आन्तरालिकः व्यंग्यार्थः वाच्यार्थापेक्षया यद्यपि प्रधानं भवति किन्तु व्यंग्यान्तरापेक्षया यत्र अप्राधान्यं भवति। आन्तरालिके व्यंग्ये ध्वनिकाव्ये सर्वथा अप्राधान्यं न भवति। वाच्यापेक्षया तत्र ही प्राधान्यं भवति और व्यंग्यान्तरापेक्षया अप्राधान्यं भवति। एवं एतादृशी स्थितिः यदा भवेत् मध्यवर्ती व्यंग्यं वाच्यापेक्षया प्रधानं व्यंग्यान्तरापेक्षया अप्रधानम्। अतः तत्र अप्रधानमेव इति व्यवहारः न संभवेत्, यतो हि तत्र वाच्यापेक्षया प्राधान्यम् अपि वर्तते। एतादृशे स्थले ध्वनित्वमेव स्वीकार्यं, तेन तस्य ध्वनित्वमेव स्वीकरणीयम्। पुनः उत्तम काव्य लक्षणे अप्रधानम एव सत् अग्रे उक्तम चमत्कार कारणम व्यंग्यम भवति। व्यंग्यार्थः यत्र चमत्कारी भवति, आनंदजनकः भवति, यस्य ज्ञानेन कश्चन चमत्कारः सहृदयैः अनुभूयते। तो व्यंग्यस्य
सर्वथा अप्राधान्यम एव अत्र न विवक्षितम अपितु तस्मिन् व्यंग्ये चमत्कार कारणत्वम अपि भवेत्। व्यंग्यम चमत्कारी भवेत्। इत्थम यस्मिन् काव्ये व्यंग्यार्थे सर्वथा अप्राधान्यम चमत्कार जनकत्वं च भवति तत्काव्यम उत्तमम उच्यते। चमत्कार कारणम इति यदि पदम न स्यात् तर्हि कः दोषः? तर्हि अग्रे उच्यते लीन व्यंग्य वाच्य चित्राति प्रसंग वारणाय चमत्कारेति चमत्कारेत्यादि। अस्याः पंक्तेः आशयः वर्तते पंडित राजानुसारेण काव्यस्य तृतीयः भेदः वर्तते वाच्य चित्रम। यत्र वाच्यालंकारस्य प्राधान्यं भवति, यत्र वाच्यचित्रं भवति वाच्यार्थे एव चमत्कारित्वं भवति। तत्र वाच्यचित्रत्वं स्वीक्रियते तो वाच्यचित्रे यस्य उदाहरणं स्वयं अग्रे दास्यते तत्र वाच्यचित्रे व्यंग्यार्थः अपि भवति। स व्यंग्यार्थः वाच्यं प्रति अप्रधानमेव भवति। वाच्यचित्रे वाच्य निरूपिता अप्रधानता व्यंग्ये भवति, किंतु तद व्यंग्यम चमत्कार कारणम न भवति। यतो हि तत्र व्यंग्यम अस्फुटं भवति, व्यंग्यम तत्र लीनं भवति, अस्फुटं भवति, निगूढ़ं भवति। अव्यंग्यम काव्यम चित्रम उच्यते। यत्र अव्यंग्यम काव्यम अत्र अव्यंग्यम इत्यत्र नयः वर्तते स ईषदर्थे अस्ति। अतः ईषद व्यंग्यकम काव्यम चित्रम भवति, वाच्य चित्रम भवति। तो वाच्य चित्रालंकारे वाच्यार्थस्य प्राधान्यं भवति, यतः वाच्यापेक्षया तत्र व्यंग्ये अप्रधानता तु अस्ति। अतः तत्र तृतीये काव्य भेदे उत्तम काव्य लक्षणस्य अतिव्याप्ति न स्यात्। एतदर्थम उक्तम कि व्यंग्यम चमत्कारी अपि स्यात्, चमत्कार कारणत्वम अपि तत्र स्यात्। वाच्य चित्रे तु व्यंग्ये केवलं वाच्यापेक्षया अप्रधानत्वम् एव भवति, तत्र चमत्कार कारणत्वं न भवति। अतएव उभयं विशेषणम् अत्र दत्तम्। व्यंग्यम इत्यस्य कि यत्र व्यंग्यम भवेत् तद् व्यंग्यम कीदृशं भवेत्? अप्रधानम् एव भवेत्। केनापि प्रकारेण तत्र प्रधानत्वं न स्यात्। पुनश्च व्यंग्यम कीदृशं भवेत्?
तो चमत्कार कारणम भवेत्, व्यंग्ये चमत्कारित्वम भवेत्, चमत्कार जनकत्वम भवेत्। वाच्य चित्रे तु व्यंग्ये वाच्यापेक्षया अप्राधान्यम अस्ति, किंतु चमत्कारित्वम नास्ति, चमत्कार जनकम तद व्यंग्यम न भवति। तो लीन व्यंग्य वाच्य चित्राति प्रसंग वारणाय लीनम वर्तते, अत्यंतम अस्फुटम वर्तते व्यंग्यम यस्मिन् एतादृशम यत् वर्तते लीन व्यंग्यम वाच्य चित्रम, तस्मिन् वाच्य चित्रे लीन व्यंग्य के वाच्य चित्रे अति प्रसंग वारणाय अति प्रसंगस्य उत्तमोत्तम काव्य लक्षणस्य अति व्याप्तेः वारणाय चमत्कार इत्यादि उक्तम, चमत्कार कारणम इति उक्तम। चमत्कारे इत्यादि इत्यनेन कारणपदं ग्राह्यं, तो चमत्कार इत्यादि उक्तम। तर्हि उत्तम काव्यस्य किं स्वरूपम् इति निष्कर्षतः वक्तुं शक्यते यत् यस्मिन् काव्ये व्यंग्यार्थे सर्वथा अप्रधानता भवति, चमत्कार कारणता च भवति, तदेव काव्यम् उत्तमम् उच्यते। इत्थं सर्वथा प्रधान चमत्कारी व्यंग्यकम काव्यम उत्तमम। मम्मटादि मते इदमेव मध्यमम् उच्यते, गुणीभूत व्यंग्यम अपि तत् कथ्यते। तो लीन व्यंग्य वाच्य चित्राति प्रसंग वारणाय चमत्कार इत्यादि उत्तम। अग्रे ग्रंथः वर्तते यत्तु अतादृशी गुणीभूत व्यंग्यम इत्यादि काव्य प्रकाशगत लक्षणे चित्रान्यत्वं टीकाकारैर् दत्तं तन्न। काव्य प्रकाशे गुणीभूत व्यंग्यस्य पंडितराज मतेन उत्तम काव्यस्य लक्षणं कृतं वर्तते। अतादृशी गुणीभूत व्यंग्यम व्यंग्ये तु मध्यमम्। अत्र अर्थः अस्ति व्यंग्ये अतादृशी, व्यंग्ये वाच्यात् अतादृशी सति। तादृश शब्देन अत्र काव्य प्रकाशे इतः पूर्वकारिकायां विद्यमानम् अतिशयिनी इति पदं परामृश्यते। तो अतिशयिनी और न अतिशयिनी, अनतिशयिनी, अतादृशी, अस्यापि अभिप्राय वर्तते वाच्यात् व्यंग्यार्थे अतादृशी अनतिशायिनी गुणीभूत व्यंग्यम भवति। अत्र काव्य प्रकाश टीकाकाराः कथयन्ति यत् चित्र काव्यात् भिन्नं
अप्रधान व्यंग्यकम काव्यम गुणीभूत व्यंग्यम उत्तमम वा वर्तते। तो चित्रान्यत्वं टीकाकारैः दत्तम, टीकाकाराः ये काव्य प्रकाशस्य सन्ति तैः उक्तम यत् गुणीभूत व्यंग्य काव्ये उत्तम काव्ये चित्रान्यत्वं भवति, चित्र काव्य भेदः भवति, चित्र प्रतियोगिक भेदाश्रयः भवति। मध्यम काव्यम मम्मट मते एतन्मते उत्तम काव्यम गुणीभूत व्यंग्यम तत् न। तो चित्रान्यत्वम इति यद विशेषणम दत्तम तन्न समीचीनम, यतो हि केचन अलंकाराः भवन्ति यत्र व्यंग्यार्थः जागरूकः स्पष्टः भवति, यथा पर्यायोक्तम पर्यायोक्तालंकारे समासोक्त्यलंकारे एवं अप्रस्तुत प्रशंसादौ अलंकारे तत्र व्यंग्यार्थः यः वर्तते स भवति स्फुटः। पर्यायोक्तादौ चित्रकाव्यतापि स्वीक्रियते एवं च गुणीभूत व्यंग्यतापि स्वीक्रियते। तो यदि उच्यते कि चित्रान्यत् काव्यम गुणीभूत व्यंग्यम अस्ति उत्तमम अस्ति, तर्हि पर्यायोक्तादौ अलंकारे चित्रान्यत्वाभावात् गुणीभूत व्यंग्यस्य व्यवहारः न स्यात्। आनंदवर्धनेन पर्यायोक्तादौ समासोक्त्यादौ गुणीभूत व्यंग्यतापि स्वीकृता अस्ति। अतः एवं न वक्तुं शक्यते यद यत्र चित्र भेदः अस्ति चित्र काव्यात् भिन्नत्वं वर्तते, अप्रधान व्यंग्यकत्वम् अस्ति, तत्रैव उत्तम काव्यत्वं भवति। अतः चित्रान्यत्वम् इति विशेषणं न देयं, तथा कृते सति पर्यायोक्तादौ मध्यम काव्यस्य व्यवहारः उत्तम काव्यस्य व्यवहारः वा पंडितराजमतेन न स्यात्। तन्न पर्यायोक्त समासोक्त्यादि प्रधान काव्येषु पर्यायोक्तम समासोक्त्यादयश्च प्रधानानि येषु एतादृशेषु काव्येषु अव्याप्त्यापत्तेः गुणीभूत व्यंग्य लक्षणस्य मम्मटकृतस्य अव्याप्तिः आपत्तेः पर्यायोक्तादौ हि चित्रत्वम् अपि स्वीक्रियते गुणीभूत व्यंग्यत्वम् अपि स्वीक्रियते। यदि चित्रान्यत्वम् गुणीभूत व्यंग्ये दीयते तर्हि यत्र पर्यायोक्तादौ चित्रत्वस्यापि सत्त्वेन अत्र गुणीभूत व्यंग्य व्यवहारः न भवेत्। पर्यायोक्तादौ अलंकारे चित्रत्वस्य चित्रकाव्यत्वस्य गुणीभूत व्यंग्यत्वस्य च उभयोः व्यवहारः भवति। अत्र सर्वे अलंकारिकाः स्वीकुर्वन्ति
तदेव अग्रे उच्यते तेषां केषां पर्यायोक्ति समासोक्त्यादि प्रधान काव्यानां गुणीभूत व्यंग्यतायाः चित्रतायाश्च सर्वालंकारिक सम्मतत्वात् सर्वैः आलंकारिकैः एतत् सम्मतं वर्तते स्वीकृतं वर्तते यत् पर्यायोक्तादि प्रधान काव्येषु चित्रत्वस्यापि व्यवहारः भवति गुणीभूत व्यंग्यत्वस्यापि व्यवहारः भवति। पर्यायोक्तादि प्रधान काव्येषु चित्रतायाः गुणीभूत व्यंग्यतायाश्च व्यवहारः सर्वैः आलंकारिकैः ध्वनिवादिभिः कृतः। अतः सर्वालंकारिक सम्मतत्वात् सर्वैः ध्वनिवादिभिः आलंकारिकैः स्वीकृतत्वात्। इत्थम् उत्तम काव्य लक्षणं कृतं तत्र प्रसंगे एतादृशी गुणीभूत व्यंग्यम् इत्यादि काव्य प्रकाशे यत् लक्षणं वर्तते तस्य व्याख्यानं यत् टीकाकारे कृतं तत्र दोषः चित्रान्यत्व निवेशे अव्याप्ति रूपः दोषः पर्यायोक्तादौ दर्शितः। अतः उत्तम काव्यम किम उत्तरम भवति यत्र व्यंग्यम सर्वथा अप्रधानम भवति चमत्कार कारणम च भवति तत्काव्यम उत्तमम उच्यते। अस्य उदाहरणं दीयते। उदाहरणं राघव विरह ज्वाला संतापित सह्य शैल शिखरेषु शिशिरे सुखं शयानाः कपयः कुप्यन्ति पवनतनयाय। कपयः वानराः ये सन्ति ते शिशिरे शिशिरकाले शीतर्तौ सुखेन शयाना सन्ति सुखपूर्वकं शेरते स्म सुखपूर्वकं शयनं कुर्वन्ति स्म। कुत्र तस्सह्य शैल शिखरेषु सह्य नामकः सह्याद्रिः सह्य शैलः जः वर्तते तस्य शिखरेषु शृंगेषु शिशिरकालेऽपि कपयः वानराः सुखेन शयनं कुर्वन्ति स्म। यतो हि तत्र शैत्यं न आसीत् कारणं सह्य शैलः जः वर्तते स संतापितः अस्ति। केन तो राघव विरह ज्वालाभिः। राघवः भगवान् रामः सीता विरहे वर्तते। विरहाग्निः अतीव वृद्धिं प्राप्तः। अतः भगवतः शरीरम् अपि संतापितं वर्तते। तत्संयोगात् विरहि भगवत संयोगात् समग्रः सह्य पर्वतः अपि संतप्तः जातः उष्णः जातः। अतः एतादृशस्य सह्य शैलस्य शिखरेषु शिशिरे सुखं शयानाः ये सन्ति कपयः ते पवनतनयाय कुप्यन्ति। पवनतनयः यः हनुमान् तस्मै हनुमते कुप्यन्ति। अत्र प्रतिपादितं यत् सीता विरहानलः ताप
तावत् वृद्धिं गतः यावता भगवत संतप्त भगवत शरीर संयोगात् समग्रः अपि सह्य पर्वतः संतप्तः जातः तेन शैत्यं तत्र न आसीत् अतः कपयः सुखेन निर्वस्त्राः कपयः सुखेन तत्र शयनं कुर्वन्ति किन्तु शयानाः सन्तः एव ते पवनतनयाय कुप्यन्ति हनुमति क्रोधं कुर्वन्ति इति वर्तते वाच्यार्थः। राघव विरह ज्वाला संतापित सह्य शैल शिखरेषु शिशिर काले सुखम शयानाः कपयः पवनतनयाय कुप्यन्ति इति वाच्यार्थः। अयम वाच्यार्थः असंगतः प्रतीयते यत् हनुमान् कथं तेषां क्रोधस्य विषयः स्यात् कस्मात् कारणात् कवयः पवनतनयाय कुप्यन्ति। तो अयम वाच्यार्थः तावत् युक्तियुक्तः न प्रतीयते यावत् व्यंग्यार्थः अत्र न ज्ञायते। तत्र व्यंग्यार्थः वर्तते यत् सह्य शैल शिखरे कपयस्तु शिशिरकाले सुखं शयानाः आसन् किन्तु तदानीम् एव हनुमान् आगतः स सीतायाः सन्देशं रामं श्रावयामास। तो रामः यदा सीतायाः कुशलं ज्ञातवान् तदा तस्य विरहाग्निः मंदः जातः। अतः सह्य शैलः यः वर्तते सोऽपि शीतः जातः। सुखं शयानाः कपयः शैत्यजन्यां पीडाम् अनुभूतवन्तः। अतएव हनुमति कोपं कृतवन्तः कि अस्मिन्नेव काले भवान् आगत्य भगवन्तं रामं कथं शिशिरीकृतवान्। तो अत्र व्यंग्यार्थः वर्तते अत्र अस्मिन् पद्ये जानकी कुशलावेदनेन राघवः शिशिरीकृतः इति व्यंग्यम्। इति यत् व्यंग्यं वर्तते तत् वाच्यं साधयति। वाच्यं प्रति अंगं वर्तते। एतद् व्यंग्यार्थं विना कपि कर्तृक हनुमदुद्देश्यक कोपरूपस्य वाच्यस्य सिद्धिः न संभवति। अतः जानकी कुशलावेदनेन राघवः शिशिरीकृतः इति व्यंग्यं वाच्यस्य साधकत्वेन अप्रधानम् अस्ति। किंच चमत्कारी अपि वर्तते। अस्य व्यंग्यस्य ज्ञानेन कश्चन चमत्कारः कश्चन आनन्दः सहृदयैः अनुभूयते। तो जानकी कुशलावेदन करणक राघव शिशिरीकरण रूपे व्यंग्यार्थे वाच्यापेक्षया अप्राधान्यं वर्तते।
चमत्कार कारणत्वं चापि अस्ति। अतः अत्र उत्तम काव्यम् अस्ति। तो अत्र जानकी कुशलावेदनेन राघव शिशिरीकृतः इति व्यंग्यम् आकस्मिक कपिकर्तृक हनुमद विषयक कोपोपपादकतया कपीनां हनुमन्तं प्रति कोपः न प्रसिद्धः। अकस्मात् ते कथं कोपं कृतवन्तः इति यह वाच्यार्थः तस्य उपपादकतया। आकस्मिकः यह वर्तते कपिकर्तृकः। कपिः कर्ता अस्ति यस्य स कपिकर्तृकः। एवं च हनुमद विषयकः। हनुमान् अस्ति विषयः यस्य स हनुमद विषयकः यः वर्तते कोपः। आकस्मिकः अकस्मात् भवः कपिकर्तृकः हनुमद विषयकः यः वर्तते कोपः वाच्यार्थः तस्य कोपस्य उपपादकतया साधकतया गुणीभूतं वर्तते। वाच्यं प्रति अप्रधानीभूतं वर्तते। अंगम यद् भवति साधकम उपकारकम यद् भवति तत् अप्रधानं भवति। किंतु एतद् व्यंग्यं चमत्कारी अस्ति। कथं? यथा काचन राज्ञी दुर्भाग्यवशात् दासी भवति तो सा तु अप्रधानी भूता, किंतु दासत्वावस्थायामपि सा चमत्कारिणी प्रभावशालिनी भवति। यथा द्रौपदी अज्ञातवासे विराटस्य राज्ये दासी जाता, अतः सा तदानीम् अप्रधानी भूता, किंतु सा एव चमत्कारिणी। तद्दर्शनेन आनन्दः समेषां जायते स्म। अतएव कीचकः अन्याम् उपेक्ष्य ताम् इच्छति स्म। तो यथा द्रौपदी दुर्दैववशात् दास्यम् अनुभवन्ती अपि कमनीया एव रमणीया एव आसीत्, तस्याः रमणीयतायां कश्चन ह्रासः न जातः। तथैव अत्र जानकी कुशलावेदनेन राघव शिशिरीकृतः इति व्यंग्यार्थः यः वर्तते स वाच्यसाधकतया वाच्यस्य दासभूतः अस्ति, किंतु स एव चमत्कारी वर्तते। तदेव उच्यते अत्र जानकी कुशलावेदनेन राघव शिशिरीकृतः इति व्यंग्यम् आकस्मिक कपिकर्तृक हनुमद विषयक कोपोपपादकतया गुणीभूतम् अपि, यद्यपि गुणीभूतम् अस्ति, वाच्यं प्रति अप्रधानम् अस्ति, तथापि दुर्दैववशतः दुर्भाग्यवशात् दास्यम् अनुभवत् राजकलत्रमिव। दास्यम् अनुभवत् यत् वर्तते राजकलत्रम्, राज्ञी जा वर्तते, तो राजकलत्रम् इव कामपि कमनीयतां कामपि अनुभव गम्यां शब्देन अप्रतिपाद्यां अनिर्वाच्यां कमनीयतां
मने रमणीयतां सौंदर्यम् आवहति धारयति। दुर्दैववशेन दासीभूतापि यथा काचन राज्ञी कमनीयतां धारयति कमनीया भवति तथैव जानकी कुशलावेदनेन राघव शिशिरीकृतः इति व्यङ्ग्यार्थः। वाच्यसाधकत्वेन अप्रधानीभूतः अपि कमनीयताम् आवहति रमणीयः वर्तते। एवं उत्तम काव्यस्य लक्षणम् एतस्य उदाहरणं च अत्र प्रदत्तम्।